ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकम् 18 श्लोका 4। तत्नाशात् तन्नाशात् तन्नाशात् खलजनभीरुकैः मुनीन्द्रैः खलजनभीरुकैर्मुनीन्द्रैः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा तन्मात्रा चिरपरिरक्षिते तदङ्गे चिरपरिरक्षिते तन्मात्रा चिरपरिरक्षिते तदङ्गे तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्त अघे परिमथितात् अथ उरुदण्डात् परिमथितादथ उरुदण्डात् परिमथितादथोरुदण्डात् त्यक्ताघे परिमथितादथोरुदण्डात् दोर्दण्डे परिमथिते त्वम् आविरासीः दोर्दण्डे परिमथिते त्वमाविरासीः त्यक्ताघे परिमथितादथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः त्यक्ताघे परिमथितादथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथितादथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथितादथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथितादथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथितादथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः।